पुरुषोत्तम प्राप्ति योगः श्री भगवान उवाच ऊर्ध्वमूलमदशाखम् अश्वत्थम प्राहुर अव्ययम् चन्दांसि यस्य पर्णानि यस्तं वेद स वेदवेत् अदश्चोर्ध्वं प्रशितास्तस्य शाखा गुण प्रवृत्ति विषय प्रवाला अदश्च मूलानि संततानि कर्मानुबंधिनी मनुष्यलोके न रूपमस्येह ततोपलभ्यते नान्तो न चादेर्न च संप्रतिष्ठा अश्वत्थमेन सुविरूढमूलम् असंगशस्त्रेण दृढिः न चित्वा ततः पदं तत्परिमार्गितव्यं यस्मिन् गतानि निवर्तन्ति भूयः तमेव चाद्यं पुरुषं प्रपद्ये यतः प्रवृत्ति प्रशिता पुराणी निर्माणमोहाजितसङ्गदोषा अध्यात्मनित्या विनिवृत्तकामा द्वन्द्वैर्विमुक्ता सुखदुःखसंज्ञैर्गच्छन्त्यमूढा पदमव्ययं तत् न तद्भासयते सूर्यो न शशांको न पावकः यत्कत्वा न निवर्तन्ते तद्धाम परमं मम ममैवांशो जीवलोके जीवभूतः सनातनः मनःशस्त्राणीन्द्रियाणि प्रकृतिस्थानि कर्षति शरीरं यदवाप्नोति यच्चाप्युत्क्रामतीश्वर गृहीत्वैतानि संयाति वायुर्गन्धानि वाशयात् स्तोत्रं चक्षुस्पर्शनं च रसनं घ्राणमेव च अदिष्टाय मनश्चायम् विषयानुपसेवते उत्क्रामन्तं स्थितं वापि पुञ्जानं वा गुणान्वितं विमूढानानुपश्यन्ति पश्यन्ति ज्ञानचक्षुषा यतन्तो योगिनश्चैनं पश्यन्त्यात्मन्यवस्थितं यतन्तोऽप्यकृतात्मानो नैनं पश्यन्ति चेतसः यदा नित्यगतं तेजो जगद्भासयते किलं यच्चन्द्रमसि यच्चाग्नो तत्तेजो विधिमामकं गामावेश्य च भूतानि धारयामहमोजसां पुष्णामीषौषधी सर्वा सोमो भूत्वा रसात्मकः अहं वैश्वानरो भूत्वा प्राणिनां देहमाश्रितः प्राणाप्राणसमायुक्त पचान्यन्नं चतुर्विधं सर्वस्य चाहं हृदि सन्निविष्टो मत्तस्मृतिज्ञानमपोहनं च वेदेश्च सर्वैरहमेव वेद्यो वेदान्तकृत्वेदमिदेव चाहं द्वाविमो पुरुषो लोके शरशाचर एव च शरसर्वाणि भूतानि कूटस्थो शर उच्यते उत्तमः पुरुषस्त्वन्यः परमात्मेत्युपधारित यो लोकत्रयमाविश्य विवर्तव्य ईश्वर यो मामेव यस्मात् शरतीतोऽहम् अक्षरादपि चोत्तम आतोऽस्मि लोके वेदे च प्रथितः पुरुषोत्तम यो मामेव मत्समूढो जानाति पुरुषोत्तम स सर्वविद्भजति मां सर्वभावेन भारत इति गुह्यतमं शास्त्रम् इदमुक्त्वा मयानक एतत् बुद्ध्वा बुद्धिमान् स्यात् कृतज्ञदश भारत ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे भक्तियोगो पुरुषोत्तमप्राप्तियोगः पञ्चदशोऽध्यायः।